संद्रस्तभोजक्षितिपतिवचसा प्रस्तुते मल्लतूर्ये सङ्घे राज्ञां च मञ्जान् अभिययुषि गदे नन्दगोपेऽपि हर्म्यम् कंसे सौधाधिरूढे त्वमपि सह बलः सानुगश्चारुवेषो रङ्गद्वारं गतो भूः कुपितकुवलया पीढनागावलीढम् पातिष्ठापेहि मार्गाद् द्रुतमिति वचसा निष्ठुरक्रुद्धबुद्धेः अम्बष्ठस्य प्रणोदाद् अधिगजवजुषा हस्तिना गृह्यमाणः केलीमुक्तोऽथ गोपी कुचकलशचिरस्पर्धिनं कुम्भमस्य व्याहत्याली यथास्त्वं चरणभुवि पुनर्निर्गतो वल्गुहासी हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनस्येव्यधावन् गजेन्द्रम् क्रीडन्नापात्य भूमौ पुनरभिपततः तस्य दन्दं सजीवम् मूलादुन्मूल्य तन्मूलगमहितमहामौक्तिकान्यात्ममित्रे प्रादास्त्वं हारमेभिः ललितविरजितं राधिकायै दिशेति गृह्णानं दन्दमंसे युधमदहलिना रङ्गमङ्गाविशन्दम् त्वामङ्गल्याङ्गभङ्गीरभसहृतमनोलोचना वीक्ष्य लोकाः हंहो धन्यो हि नन्दो नहि नहि पशुपालाङ्गना नो यशोदा नो नो धन्ये क्षणाः स्मस्त्रिजगदि वयमेवेति सर्वे शशंसुः पूर्णं ब्रह्मैव साक्षात् निरवधि परमानन्दसान्द्रप्रकाशम् गोपेषु त्वं व्यलासीः न खलु बहुजनैः तावदावेदितो भूः दृष्ट्वाथ त्वां तदेदं प्रथममुपगते पुण्यकाले जनौखाः पूर्णानन्दाविपापाः सरसमभिजगुः त्वत्कृतानि स्मृतानि चाणूरो मल्लवीर स्तदनु नृपगिरा मुष्टिको मुष्टिशाली त्वां रामं चाभिभेदे झडझडितिमिधो मुष्टिपातातिरूक्षम् उत्पातापातनाकर्षण विविधरणान्यासतां तत्र चित्रम् मृत्योः प्रागेव मल्लप्रभुरगमदयम् भूरिशो बन्धमोक्षान् हा दिक्कष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो व्रजामस्त्वरितमिति जने भाषमाणे तदानीम् चाणूरं तं करोद्भ्रामणविगलदसं बोधयामासितोर्व्यां पिष्टो भून्मुष्टिकोऽपि द्रुतमदहलिना नष्टशिष्टैर्दधावे कंसः संवार्य तूर्यं घलमतिरविदन् कार्यमार्यान् पितृंस्तान् आहन्तुं व्याप्तमूर्तेः तव च समशिशब्दूरमुल्सारणाय रुष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्जन्नुदञ्जद् गड्गव्यावल्गदुःसङ्ग्रहमपि च हठात् प्राग्रहीरौग्रसेनिम् सद्यो निष्पिष्टसन्धिं भुवि नरपदिमापात्य तस्योपरिष्टात् त्वय्यापात्ये तदैव त्वदुपरि पतितानाकिनां पुष्पवृष्टिः किं किं ब्रूमस्तदानीं सततमभिविया त्वद्गदात्मा सभेजे सायुज्यं त्वद्गदोत्था परमपरनीयं वासना कालनेमेः तद्भ्रातृन्नष्टपिष्ट्वा द्रुतमथ पितरौ सन्नमन्नुग्रसेनं कृत्वा राजान
परमुच्चैः यदुकुलमखिलं मोदयन् कामदानैः भक्तानामुत्तमं चोद्धवममरगुरोः आप्तनीतिं सखायं लब्ध्वा तुष्टो नगर्याम् पवनपुरपते वृन्दि मे सर्वरोगान्। सर्वत्र गोविन्दनाम सङ्कीर्तनम्। गोविन्द गोविन्द।